चैतन्यं शाश्वतं शांतं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः गुरवे सर्वलोकानां भिषजे भवरोगिनां निधये सर्वविद्यानां दक्षिणामूर्तये नमः वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पञ्चाननतनूद्भूतान् पञ्चाक्षरमनुपमान् पञ्चसूत्रकृतो वन्दे पञ्चाचार्यान् जगद्गुरोन् त्रैलोक्यसम्पदालेख्य समुल्लेखनभित्तये सच्चिदानन्दरूपाय शिवाय ब्रह्मणे नमः यामाहुः सर्वलोकानां प्रकृतिं शास्त्रपारगाः तां धर्मचारिणीं शम्भो प्रणमामि परां शिवाम् ओ देवीं वाचमजनयन्त देवाः ताम् विश्वरूपाः पसवो वदन्ति सा नो मन्द्रे शमोर्जन् दुहाना धेनुर्वाघस्मानुपसुष्टुतये तु शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणा पुंसां सर्वतो जयमङ्गलम्